कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः सम्मर्ताग्निगणिप्रदीप्तगणकप्रस्पर्धितयो वयम् गम्भीरध्वनिसामवेदजनकं ताम्रादरं सुन्दरम् अर्धेन्दुद्विजुलाललिङ्गमजटाभारप्रबद्धोरगम् वन्दे सिद्धपुराधुरेन्द्रणमिदं पूर्वमुखं शूलिनः साङ्गतपरिवारसमेतान्नपूर्णाङ्गराज्यवेद महाकाली महालक्ष्मी महादुर्गे पूर्णेश्वरी नमो नमः मोक्षीरेणास्तमयामि मोक्षीरेणास्तमयामि तदशुद्धोदकम् आरोहितामयोगवस्थानमूर्तिददातना महेरण यजक्षते यो शिवतमोनस्तस्य भावेन मुषदेविममातरः तस्मादर्गमावो यस्य क्षया हिन्वदा आमोदनयदातरः शुद्धो कृष्णामूर्पयामि अग्नादग्नास्नपयामि तदित्राणुनागरं कृष्णार्पद्रवादिनः सुरगिनावगागनप्रणहायानुषिदानिषतु वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः छन्दास्तमयामि कृष्णानन्तरं शुद्धानकृष्णानं समर्पयामि घृतं निमिक्षणे घृतमस्ययान घृतेष्वतो घृतमस्यदान अरस्वतमाहामादिस्यस्ताः घृतं वृषभलक्षयम्यम् आद्येन स्तमयामि आद्यस्नानान् शुद्धोपरिष्णान् समर्पयामि मधुमातारुदायणलक्षरन्ति सुन्दरः मार्गेण सन्तोषति मधुनक्तमदोषसि मधुमत्पार्थिवपूजः मधुद्योरत्सरपिता मधुमान् मामरत्मतिर्मधुमान् मस्तु सूर्यः मार्गेयामो भवन्तु नः मधुना स्मरयामि मनुष्णानां शुद्धोदकस्नानं समर्पयामि स्वादुर्भवद्वदिव्याय जन्मने स्वादरिन्द्राय धोबीघ्नाम्ने स्वादरमित्राय वरुणाय मायवे बृहस्पतये मधुमागुम्मदाभ्यः ईशानसर्वविद्यानामीश्वरसर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शर्करयास्तमयामि शर्करस्नानानन्तरं शुद्धोदकं समर्पयामि या परनीया अबलावृन्नायाश्च विष्णुनेः बृहस्पतिप्रसूतास्तानो विन्दन्तागुम्भगाः फलं मनोरसपरं पुत्रमौत्रप्रवर्धनं तस्मादस्य प्रदानेन दुःशान्तिं प्रयच्छमे या परनीया बलावृन्नायाश्च विष्णुनेः बृहस्पतिप्रसूतास्तानो हरं मनोरसवरं पुत्रपौत्रक्षवर्धनं हर्मादस्य प्रदानेन अधशान्तिं प्रयच्छ मे
ॐ सम्प्राजं जनिराजं जाविद्वेर्याणगृहे लक्ष्मीरास्पस्या